स्वामी समर्थ नमस्कार स्वामी भक्तान आज मार्गशीर्ष महिन्यातील मोठा मंगळवार आहे आणि या दिवशी विघ्नहर्ता गणेशाचा एक मंत्र सांगणार आहे या मंत्राचे नियमितपणे एकशे आत वेळा जप किंवा श्रवण केल्याने आपल्या जीवनातील सर्व दुःख गरिबी दूर होणार आहे मंगळवारचा दिवस गणपती बाप्पांना समर्पित आहे सुखकरता हरता गणपती बाप्पा भक्तांच्या सर्व कष्ट दूर करतात म्हणून आज आपण गणपती बाप्पांना प्रसन्न करून घेणारा हा मंत्र ऐकणार आहे भक्तानु हा मंत्र खूप प्रभावी व शक्तिशाली आहे या मंत्राचे नामस्मरण शुद्ध मनाने केल्याने त्याचा चमत्कार नक्की होईल हा मंत्र तुम्ही सर्व रखडलेली कामे पूर्ण करेल गणपती बाप्पांच्या कृपेने आपली सर्व इच्छा पूर्ण होतील म्हणून आज हा मंत्र नक्की ऐका हा मंत्र ऐकण्यासाठी तुम्ही तुमच्या घरात किंवा दुकानात व्यवसायाच्या ठिकाणी हा मंत्र मोबाईलवरही लावू शकता आणि हा मंत्र संपूर्ण श्रवण करू शकता फक्तांनु हा मंत्र तुम्ही कमीत कमी, कमी एकशे आठ वेळा किंवा त्यापेक्षा जास्त नक्की ऐका आणि असेच मंत्र ऐकण्यासाठी आजच आपल्या या चॅनेलला सबस्क्राईब करा आणि कमेंटमध्ये श्री गणेशाय नम किंवा जय श्री गणेश नक्की लिहा चला तर मग भक्तानू या मंत्राला सुरुवात करूया ओम वक्रतुंडाय महाकाय सूर्य कोटी समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्न कार्यशु सर्वदा ओम वक्रतुण्डाय महाकाय सूर्यकोटि सूर्यकोटिम्रभ निर्विघ्न सर्व कार्यशु सर्वदा ओम वक्रतुण्डाय महाकाय सूर्यकोटि सूर्यकोटिम्रभ निर्विघ्न कार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं सर्व कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्न सर्व कार्यशु सर्वदा ओम वक्रतुण्डाय महाकाय सूर्यकोटि सूर्यकोटिम्रभ निर्विघ्न कार्यशु सर्वदा ओम वक्रतुण्डाय महाकाय सूर्यकोटि सूर्यकोटिम्रभ निर्विघ्न सर्व कार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कूर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा ॐ वक्रतुण्डाय महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुर्मे देव सर्वकार्यशु सर्वदा